अभिवादये अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। संसदि अनुष्ठीयमानस्य अर्थसङ्कल्पसत्रस्य अद्य षष्ठं दिनं। लोकसभायाम् अर्थसङ्कल्पविषये भवेत् चर्चा। परं निर्वासितभारतीयप्रकरणे विपक्षिपक्षतः कोलाहलः सम्भाव्यते। भारतपक्षतः बांग्लादेशे शेख मुजिबुर रहमान इत्येतस्य गृहे हिंसाचारस्य निन्दा। विदेशमन्त्रालयेन कथितं बांग्ला गौरवप्रतीकस्य विनाशः बांग्लादेशस्य राष्ट्रियचेतनाम् आलक्ष्य गभीरः आघातः। सिख धर्मावलम्बिनां विरोधे कृते हिंसाचारे अद्य पूर्वकांग्रेस सांसदं सज्जन कुमारम् आलक्ष्य दिल्लीस्थितः न्यायालयः विनिर्णयं प्रकाशयेत्। सरस्वती विहारस्थले पितृपुत्रहत्या विषयकमस्ति प्रकरणम्। रिजर्व बैंक इत्येतेन सम्बद्धा समितिः अद्य मुद्रानीतिगतप्रातिशत्यविषये कुर्यात् घोषणाम्। धनात्मकार्थसङ्कल्पप्रस्तुतेः पश्चात् जनानां वर्धिताः सन्ति आशाः। अथ इंग्लैंड दलं पराजित्य भारतेन आरब्धा एकदिवसीया श्रृंखला। हर्षित राणा रवीन्द्र जडेजा इत्येतयोः सम्यक् कन्दुकक्षेपपरं प्रदर्शनं। श्रेयस शुभमन अक्षर इत्येतेषां च वेल्लकेन भद्रतरं प्रदर्शनम्। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमंत्री नरेन्द्र मोदी राज्यसभायां राष्ट्रपतेः सम्बोधनम् अनुसृत्य आयोजिते चर्चासत्रे स्वप्रत्युत्तरं प्रकाशितवान्। अनुक्रमं स्वतृतीयकार्यकालस्य विषये प्रधानमंत्री कथितवान् यत् जनादेशः प्रमाणीकरोति यत् जनता अस्माकं विकासप्रारूपं दृष्टवती, अवगतवती अथ समर्थितवती अपि इति। अत्रान्तरे प्रधानमंत्री प्रथमं हि राष्ट्रम् इत्येतां प्रशासनस्य नीतिं प्रतिपादितवान्। जातिवादप्रसारविषये कांग्रेसदलं समेत्य एनडीए इत्येतदन्तर्गतानि दलानि प्रधानमंत्री भृशं भर्त्सितवान्। अथ कथितवान् यत् तदीयप्रशासनेन उक्तसन्दर्भे पदक्षेपाः विहिताः सन्ति। तावत् प्रधानमंत्री मोदी कृषककल्याणाय अथ नारीशक्तेः विकासाय कृतान् प्रयासान् उपस्थापितवान्। प्रधानमंत्री उक्तवान् यत् कांग्रेसदलेन सदैव संविधानभावनायाः तिरस्कारः विहितः अस्ति। प्रधानमंत्री कथितवान् यत् प्रवर्तमानप्रशासनं संविधाननिर्मातॄणां भावनायाः सम्मानपुरस्सरम् अग्रे वर्धते इति। मैं आज बड़े संतोष के साथ कह सकता हूं कि हमारे संविधान निर्माताओं की जो भावना थी उसी का आदर करते हुए, उसी से प्रेरणा लेते हुए हम आज आगे बढ़ रहे हैं। कुछ लोगों को लगता होगा ये यूसीसी क्या लाए हैं, लेकिन जो संविधान सभा की डिबेट पढ़ेंगे उनको पता चलेगा कि हम उस भावना का यहाँ लाने का प्रयास कर रहे हैं। कुछ लोगों की राजनीति आड़े आती होगी, लेकिन हम संविधान निर्माताओं की भावना को जीते हैं ना, तब जाकर के ये साहस करते हैं और कमिटमेंट के साथ पूरा करने का प्रयास करते हैं। विदेशमंत्री डॉक्टर एस जयशंकरः राज्यसभायां लोकसभायां च संयुक्तराज्यामेरिकादेशे अवैधरूपेण वसतां भारतीयानां निर्वासनप्रकरणे वक्तव्यं प्रकाशितवान्। विदेशमंत्री संयुक्तराज्यामेरिकादेशात् अद्यावधि भारतस्य निर्वासनपराणां जनानां विवरणम् अपि सदनसमक्षम् उपस्थापितवान्। विदेशमंत्री राज्यसभायां स्ववक्तव्यक्रमे निरूपितवान् यत् संयुक्तराज्यामेरिकादेशे अवैधरीत्या निवसतां भारतीयानां निर्वासनप्रक्रिया नवीना नास्ति। अतः सर्वेषाम् अपि देशानां दायित्वं भवति यत् तेषां नागरिकाः विदेशेषु अवैधरीत्या वसन्ति चेत् ते तैः देशैः समाकरणीयाः इति। विदेशमंत्री एतदपि उक्तवान् यत् उक्तप्रकरणम् अवलम्ब्य वयं संयुक्तराज्यामेरिकादेशेन समं संवादं साधयामः अथ सुनिश्चितं कुर्मः यत् ततः निर्वासनपरैः जनैः समं दुर्व्यवहारः कथमपि न भवेत् इति।
engaging the U.S. government to ensure that the returning deportees are not mistreated in any manner during the flight. At the same time, the House will appreciate that our focus should be on strong crackdown on the illegal migration industry, while taking steps to ease visas for the legitimate traveler. On the basis of information provided by returning deportees about the agents and others involved, law enforcement agencies will take necessary preventive and exemplary actions. राष्ट्रपति पदासीना द्रौपदी मुर्मुः संयुक्त राष्ट्र महासभायाः 79 संख्याकस्य सत्रस्य अध्यक्षं फिलेमोन यांग इत्येतं मिलितवती। फिलेमोन यांग इत्येतस्य स्वागतसन्दर्भे राष्ट्रपतिवर्यया तदीयं नेतृत्वं प्रशंसितम्। अत्रान्तरे राष्ट्रपतिना गतवर्षस्य सेप्टेम्बर् मासे न्यूयॉर्क नगरे आयोजिते भविष्यार्थं सन्धिविषयके शिखरसम्मेलने संयुक्तराष्ट्रमहासभायाः अध्यक्षस्य भूमिका अपि अनुशंसिता। सममेव राष्ट्रपतिपदासीना द्रौपदी मुर्मुः संयुक्तराष्ट्रं समेत्य वैश्विकदक्षिणवर्तिदेशानां हितरक्षायै भारतपक्षतः सहयोगं समाश्वासयत्। अथ संयुक्तराष्ट्रसुरक्षापरिषदि परिष्कारादिविषयेषु शीघ्रं व्यापकं च परिवर्तनमुद्दिश्य बलं प्रादात्। राष्ट्रपतिभवन परिसरे स्थितम् अमृतोद्यानं नयनगोचरीकर्तुं सामान्यजनाः भवेयुः विशिष्टाः वा सर्वे एव राष्ट्रपतिभवने गच्छन्तः सन्ति। गतदिने यदा भारतस्य पूर्वक्रिकेट्क्रीडकः भारतरत्नोपाधिभूषितः च सचिन तेन्दुलकर इत्येषः राष्ट्रपतिभवनं प्राप्तवान् तदा स्वयं राष्ट्रपतिः तदीयसम्माने तत्र उपस्थितः अभवत्। अथ सचिन तेन्दुलकरेण सह अमृतोद्यानस्य भ्रमणम् अकरोत्। अत्रान्तरे सचिन तेन्दुलकरः राष्ट्रपतिवर्यायै युतकरूपं वस्त्रविशेषम् उपाहृतवान्। ततः पश्चात् सचिन तेन्दुलकरः राष्ट्रपतिभवन विमर्शशृङ्खलायाः मञ्चमुपेत्य तत्र आयोजिते कार्यक्रमे निजखेलजीवनेन सम्बद्धान् अनुभवान् सभागारोपस्थितैः जनैः सह सविस्तरं संविभाजितवान्। सममेव असौ युवक्रीडकेभ्यः स्वलक्ष्यसन्धानाय अपेक्षितान् परामर्शान् अपि प्रदत्तवान्। नवदिल्ली स्थितस्य प्रसिद्धस्य जवाहरलाल नेहरू विश्वविद्यालयस्य 8मः दीक्षान्तसमारोहः ह्यः समायोजितः। दीक्षान्तसमारोहे एतस्मिन् 27% अपि अधिकछात्राः उपाध्यादिभिः समलङ्कृताः। विशिष्टं हि समारोहमेतं भारतीयान्तरिक्षानुसन्धानसङ्घटनस्य भूतपूर्वः अध्यक्षः प्रसिद्धः अन्तरिक्षवैज्ञानिकः च डॉक्टर एस सोमनाथः मुख्यातिथित्वेन व्यभूषयत्। छात्रान् सम्बोधयन् असौ प्रत्यपादयत् यत् अन्तरिक्षविज्ञानप्रविधिक्षेत्रे साम्प्रतं भारतं शक्तिपुञ्जस्वरूपं जातमस्ति इति। When I joined ISRO, there were a lot of problems of failures. The rockets were not going all right, and we were criticized for being always launching the rocket to the sea. But from those times that we have now made name for ourselves, it's a result of the commitment and the dedication of large number of people. I think it's not just few individuals that really made that impact. In ISRO, I think we have done great work. We have now become a technology powerhouse in terms of space technology. Not only that, in many other areas, really it's growing. Technology, for example, is changing so fast. And in many domains that you will see that the current domains of work that you do, but after your graduation that you get into the real life, you will see the challenges in front of you because of the rate at which the technology and knowledge is growing. साम्प्रतं महाकुम्भसम्बद्धाः वार्ताः। महाकुंभे ऐषमः जनजाति सांस्कृतिक समागमः ह्यः प्रभृति समारब्धः। एतस्मिन् हि कार्यक्रमे देशस्य विभिन्नभागेभ्यः 15,000 आदिवासिनः सहभागं कुर्युः। अवाप्तायाः सूचनायाः अनुसारेण 6 दिवसीये उत्सवावधौ सर्वे प्रतिभागिनः जनजातीय संस्कृतेः सम्बद्धपरम्पराणां च संरक्षणपरं संकल्पं कुर्युः। वस्तुतः बिरसा मुण्डा इत्येतस्य सार्धैकशततमीं जन्मजयन्तीम् उपलक्ष्य 25,200 वर्षम् एतत् जनजातीय गौरववर्षत्वेन घोषितमस्ति इति ध्यातव्यम्। संगमक्षेत्रे प्रयागराजे समायोज्यमाने पवित्रे महाकुम्भमेलके आस्था सहकृतायाः संस्कृतेः अप्रतिमः संगमः दृश्यमानः अस्ति।
संगमतटे प्रतिदिनं गंगार्चनं विधीयते। तत्र महाकुंभमेलके सम्प्राप्ताः लक्षशः श्रद्धालवः संगमघट्टे गंगातटं निकषा दिव्यतया भव्यतया च नीराजनं सम्पादयन्ति। अथ हर हर गंगे इत्युद्घोषविशेषं च सहर्षं साधयन्ति। प्रयागराजं समागतैः श्रद्धालुभिः तावत् महाकुंभमेलकं सम्प्राप्य प्रशासनं समुचितव्यवस्थोपपादनार्थं श्लाघितम्। साम्प्रतम् अन्ताराष्ट्रियाः वार्ताः। संयुक्तराज्यामेरिकादेशस्य विदेशसचिवः मार्को रूबियो इत्यसौ उद्घुष्टवान् यदसौ जोहान्सबर्गनगरे आयोजयिष्यमाणे G20 इत्याख्यशिखरसम्मेलने भागं न गृह्णीयात् इति। असौ मन्तव्यमेतत् एक्स इत्याख्ये सामाजिकान्तर्जालफलके स्वलेखामाध्यमेन प्रकाशितवान्। मार्को रूबियो इत्येतेन उक्तं यत् दक्षिणाफ्रिकादेशः भर्त्सनापरं प्रशासनं सञ्चालयन् अस्ति, नाम तत्र नैजसम्पत्तीनाम् उल्लङ्घनं जायमानमस्ति इति। संयुक्तराज्यामेरिकादेशस्य विदेशसचिवेन उक्तं यत् तस्य कार्यं संयुक्तराज्यामेरिकादेशस्य हितं मनसि निधाय प्रवर्धनमस्ति, न तु करदातृनागरिकाणां धनस्य अपव्ययीकरणं, संयुक्तराज्यामेरिकाविरोधिवादस्य प्रचारणं वा इति। इतः पूर्वं संयुक्तराज्यामेरिकादेशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यसौ भविष्ये दक्षिणाफ्रिकादेशार्थं प्रदास्यमानम् अनुदानं न्यूनीकर्तुं वक्तव्यं प्रकाशितवान्। ट्रम्प इत्यसौ पूर्वमेव उक्तवान् यत् दक्षिणाफ्रिकादेशे केचन वर्गविशिष्टाः जनाः अत्यन्तं दुर्व्यवहारेण पीडिताः भवन्ति। तस्मात् एतस्य प्रकरणस्य निरीक्षणं यावत् ट्रम्प इत्यसौ दक्षिणाफ्रिकादेशार्थम् अनुदानस्य न्यूनीकरणपरं निर्णयं कृतवान्। असौ उक्तवान् यत् संयुक्तराज्यामेरिकादेशः जनैः सह जायमानेन दुर्व्यवहारक्रमेण साहमत्यं न भजते। ट्रम्प इत्यसौ पूर्वमेव प्रिटोरिया इत्यत्र भूमिगतम् अनधिकृतं स्वायत्तीकरणरूपम् आरोपमपि ख्यापितवान् अस्ति। वस्तुतः संयुक्तराज्यामेरिकादेशस्य प्रशासनसम्बद्धानाम् आङ्किकीयविवरणानाम् अनुसारेण 23-2000 दक्षिणाफ्रिकादेशार्थं प्रायः $44.4 मिलियन् मितः सहायताराशिः प्रदत्तः अस्ति इति ज्ञातव्यविशेषः। प्रयागराजे प्रवर्तमाने भव्यमहाकुम्भे प्रसिद्धा बैडमिण्टन् क्रीडिका साइना नेहवाल इत्येषा प्राप्नोत्। महाकुम्भस्य व्यवस्थाम् अवलोक्य सा उत्साहभावभरिता दृष्टा। सा महाकुम्भस्य व्यवस्थां समीक्ष्य प्रशासनं भृशं प्रशंसितवती। सा उक्तवती उत्तरप्रदेशप्रशासनं श्रद्धालुभ्यः यानि शिबिराणि अरचयत् तानि भृशं सुविधासम्पन्नानि। देशविदेशेभ्यः च आगत्य जनाः महाकुम्भे मोदमानाः दृश्यन्ते इति। क्रिकेट क्रीडायाः 20-20 प्रारूपपरायां पञ्चस्पर्धा समन्वितशृङ्खलायां प्रभुत्वपूर्णात् विजयात् पश्चात् ह्यः नागपुरे क्रीडितायां प्रथमैकदिवसीयस्पर्धायामपि भारतीयदलेन इङ्ग्लेण्ड्दलविरुद्धं जयः समर्जितः। पूर्वं क्रीडता इङ्ग्लेण्ड्दलेन 48-200 धावनाङ्काः एव अर्जिताः। 49-200 धावनाङ्करूपं लक्ष्यमनुसरता भारतेन षट्-स्तोभहानिपुरस्सरं 51-200 धावनाङ्काः अर्जिताः, अथ सप्रभुत्वं विजयः अवाप्तः। भारतपक्षतः शुभमन् गिल, श्रेयस अय्यर, अक्षर पटेल इत्येतेषां भद्रतरप्रदर्शनबलात् विजयलक्ष्यं सारल्येन अतिक्रान्तं। तावत् स्पर्धाक्रीडकरूपः पुरस्कारः शुभमन् गिल इत्येतेन विजितः। अथ स्पर्धात्रयान्वितायाम् एकदिवसीयशृङ्खलायां प्रथमाम् एतां स्पर्धां विजित्य भारतीयं दलम् अग्रे सरत्वं भजते। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।